नमः सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्य अद्य द्वितीयः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके आहत्य 8 प्रकरणानि सन्ति। तत्र समासविचारः इति लघुत्तमं प्रकरणं पूर्वस्मिन् वर्गे अस्माभिः अधीतम्। अद्य अग्रे सरामः द्वितीयं लघुत्तमं प्रकरणं प्रश्नवाचकशब्दाः। अत्र आहत्य 6 अध्यायाः सन्ति। सर्वेषाम् अपि अध्यायानाम् अद्य अध्ययनं करिष्यामः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः प्रथमः पाठः किं वा अपि इत्येतेषां त्रयाणां शब्दानां प्रश्नवाचकत्वेन प्रयोगं दर्शयति। सरलः विषयः सर्वैः ज्ञायते। किम् इति प्रश्नवाचकः शब्दः नामपदस्य अवगमनार्थं भवितुम् अर्हति, क्रियापदस्य अवगमनार्थम् अपि भवितुम् अर्हति। नामपदस्य अवगमनार्थं कथं? किं तव नाम, किं करोति, तत् किं, सः कः, सा का इत्यत्र सर्वत्र उत्तररूपेण नामपदम् उच्यते। सः किं करोति? पठनं करोति। सः कः? सः रामः। अनेन प्रकारेण एवमेव भिन्नाः विभक्तयः अपि भवितुम् अर्हन्ति। रामः कं पृष्टवान्? रामः लक्ष्मणं पृष्टवान्। सीता कस्य पत्नी? सीता रामस्य पत्नी। कस्मिन् दिने भवान् गमिष्यति? अनेन प्रकारेण क्रियायाः अवगमनार्थम् अपि किम् इति शब्दः प्रयुज्यते। किं भवान् मया सह आगच्छति? तत्र प्रश्नः कुत्र अस्ति इति चेत् आगमनक्रियाविशिष्टः प्रश्नः अस्ति। विल यू कम और विल यू नॉट कम? किं भवान् मया सह आगच्छति उत न आगच्छति? अतः अत्र क्रियाविशिष्टः प्रश्नः अस्ति। ह्यः सायंकाले किं भवान् गृहे न आसीत्? वर यू देयर और वर यू नॉट देयर? क्रियाविशिष्टः प्रश्नः अस्ति। एतां वार्तां सर्वे जानन्ति किम्? जानन्ति उत न जानन्ति? क्रियाविशिष्टः प्रश्नः अस्ति। अनेन प्रकारेण क्रियायाः अवगमनार्थं प्रयुक्तः किम् इति शब्दः क्रियाविशेषणरूपेण इत्युक्ते नपुंसकलिङ्गे द्वितीयैकवचने प्रयुज्यते। अतः अत्र कः भवान् मया सह आगच्छति इति प्रयोगः न भवति, किम् इत्येव प्रयोक्तव्यं। किं भवान् मया सह आगच्छति? ह्यः सायंकाले किं भवान् गृहे न आसीत् इति सर्वम्। द्वितीयः शब्दः वा इति। वा इति अपि अव्ययसंज्ञकः शब्दः। सर्वैः ज्ञायते। विकल्पार्थं तस्य प्रयोगः भवति, क्रियायाः अवगमनार्थम् अपि तस्य प्रयोगः भवति। विकल्पार्थं कथं? नरो वा कुञ्जरो वा, either the man or the elephant। अद्य श्वः वा करिष्यामि, अत्र स्यात् तत्र वा स्यात्। अनेन प्रकारेण ऑप्शन विकल्पः इत्यस्मिन् अर्थे वा शब्दस्य प्रयोगः सुप्रसिद्धः। तत्र क्रियायाः अवगमनार्थम् अपि वा शब्दस्य प्रयोगः भवति। सः पठति वा? इज ही रीडिंग? नासीत् वा भवान् गृहे? वर यू नॉट देयर? बालकः इतोपि नैव उत्थितवान् वा? क्रियाविशिष्टः प्रश्नः अस्ति। हैज ही वोकन अप और नॉट? लोके एवम् अपि भवति वा? दृष्टं वा त्वया? भवन्तः सर्वे श्लोकान् कण्ठस्थीकृतवन्तः वा? बहुषु उदाहरणेषु वा इति अन्ते दृश्यते, परन्तु अन्यत्रापि वा शब्दस्य उपस्थितिः भवितुम् अर्हति। क्रियापदाद् अनन्तरं वा इति शब्दः सामान्यरूपेण प्रयुज्यते। अतः दृष्टं वा, नासीत् वा, उत्थितवान् वा, भवति वा, अनेन प्रकारेण प्रयोगाः भवन्ति। साहित्ये अपि वा इति शब्दः प्रश्नरूपेण प्रयुक्तः दृश्यते। अस्ति वा इह कश्चित् पुरुषारम्भः इति महाभाष्ये उक्तमस्ति। विवेकिनाम् अपि शरीरपरिग्रहात् दुःखम् अस्ति वा? हे देवी स्मरसि वा?
अतः एतादृशाः प्रयोगाः साहित्ये अपि दृश्यन्ते। तृतीयः शब्दः अपि इति। अपि इति अव्ययसंज्ञकः शब्दः समुच्चयनिर्देशार्थं प्रयुज्यते इति सुप्रसिद्धम्। अयं शब्दः क्रियायाः अवगमनार्थम् अपि प्रयुज्यते। यथा समुच्चयनिर्देशे रामः गच्छति, लक्ष्मणः अपि गच्छति, आल्सो। अहं खादामि, अहं पिबामि अपि, तत्र क्रियापदस्य अपि समुच्चयः भवितुम् अर्हति। केवलं नामपदस्यैव समुच्चयः भवेत् इति न। अहं खादामि, अहं पिबामि अपि इति अपि साधुवाक्यमेव। क्रियायाः अवगमनार्थम् अपि इति शब्दः प्रायेण वाक्यस्य आदौ प्रयुक्तः दृश्यते। यथा अपि भवान् कुशली, आर् यू डूइंग वेल, अपि क्रियार्थं सुलभं समित्कुशं, रघुवंशे प्रयोगः अस्ति। अपि देवदत्तः गच्छेत्, अपि सर्वे जानन्ति। अनेन प्रकारेण वाक्यस्य प्रारम्भे विद्यमानः अपि इति शब्दः प्रश्नवाचकरूपेण प्रयुज्यते। एते त्रयः शब्दाः किं, वा तथा अपि इत्येतेषां वर्णनं कृत्वा तदनन्तरम् अग्रे पुस्तके काकु इति कस्यचन ध्वनेः विषये अपि उक्तमस्ति। कुत्रचित् विशिष्टस्य प्रश्नवाचकशब्दस्य इत्युक्ते किं वा अपि इत्यस्य अभावे केवलम् उच्चारणवैचित्र्यात् अपि प्रश्नः सम्भवति। The change in the tone of the statement makes it a question. एतादृशं ध्वनौ कृतं परिवर्तनं ध्वनिविशेषः काकुः इति नाम्ना ज्ञायते। तत्र कोशे काकुः इति शब्दस्य कः अर्थः दत्तः अस्ति? शोकभयादिध्वनिविकारः। ध्वनिविकारः, ट्रान्स्फॉर्मेशन in your voice because of various things, shoka, bhaya, and adi, others. It could be ananda, it could be ashanka, question, hatred, insult, any kind of feeling or any kind of thought which causes a transformation in your voice. तादृशं परिवर्तनं काकु इति नाम्ना ज्ञायते। यथा भवान् गच्छति, चेंज ऑफ टोन, जनाः एवं वदन्ति, चेंज ऑफ टोन, मया स्वीकृतं, चेंज ऑफ टोन। तादृशं केवलं श्रवणेन एव अत्र प्रश्नः अस्ति इति ज्ञातुं शक्यते। अस्य ध्वनेः एव नाम काकु इति अस्ति। अनेन प्रकारेण अस्मिन् प्रथमे पाठे किं, वा, अपि इति त्रयः प्रश्नवाचकशब्दाः तथा च काकु इति प्रश्नवाचकः ध्वनिविशेषः विस्तरेण चर्चितः अस्ति। अत्रैव भाषापाकः प्रथमः अस्मिन् पुस्तके विद्यमानः प्रथमः पाठः समाप्तः। भाषापाकः प्रथमः अस्मिन् पुस्तके विद्यमानः द्वितीयः पाठः सप्तानां ककाराणां विषये किञ्चित् प्रतिपादयति। अयं विषयः बहु सुपरिचितः। सम्भाषणवर्गस्य आदिमे दिने एव प्रायेण 7 ककाराः पठ्यन्ते। किं, कुत्र, कदा, कति, कथं, कुतः, किमर्थम् इति बहु प्रसिद्धाः 7 ककाराः। तत्र विषयस्य प्रारम्भात् पूर्वम् एकं लघुबिन्दुं वदामि। 7 ककाराः इत्यत्र समासः नास्ति। You cannot make a single word like sapta kakaraha. It has to be 2 different words, sapta and kakaraha. अतः तत्र विभक्ति प्रयोगः यदा क्रियते तदा अपि सप्त ककाराणाम् इति न वक्तव्यम्, because then it will be a samasa which is not allowed. सप्तानां ककाराणां, सप्तभिः ककारैः। अनेन प्रकारेण संख्यावाचक शब्दस्य विभक्तिः भिन्नरूपेण, ककार इति शब्दस्य विभक्तिः भिन्नरूपेण, 7 ककाराः इत्यत्र समासः न संभवति। भाषापाकः इत्यस्यैव अध्ययने अग्रे संख्यावाचक शब्दानाम् अध्ययनं यदा करिष्यामः तदा अस्मिन् विषये अस्य कारणं
इतोपि अन्ये अग्रे विद्यमानाः नियमाः स्पष्टीकरिष्यन्ते। तत्र एते सप्त ककाराः सर्वैः सुपरिचिताः। प्रथमः किम् इति शब्दः सामान्यप्रश्नार्थं प्रयुज्यते। त्रिषु लिङ्गेषु त्रिषु वचनेषु सर्वासु अपि विभक्तिषु रूपाणि भवन्ति। सर्वैः एतानि सुपरिचितानि। अन्ये अपि शब्दाः सुपरिचिताः। कुत्र इत्युक्ते कस्मिन् स्थले, कदा इत्युक्ते कस्मिन् काले, कति संख्यानिर्देशार्थं प्रयुज्यते, कति वर्षाणि अतीतानि, हाउ मेनी इयर्स, कथं पद्धत्याः निर्देशार्थं प्रयुज्यते, कथम् अस्ति भवान्, त्वम् एतत् कथम् अकरोः, हाउ डिड यू अचीव दिस। कुतः इति शब्दः कस्मात् स्थलात्, फ्रॉम वेयर, त्वम् एतत् कुतः अक्रीणाः, फ्रॉम वेयर डिड यू परचेज दिस, कुत आयातः, फ्रॉम वेयर डिड यू कम, अन्ते किमर्थं, केन कारणेन, व्हाट इज द रीजन, किमर्थम् इदं वचः, व्हाई आर यू टॉकिंग लाइक दिस, किमर्थं त्वं तूष्णीम् उपाविशः, व्हाई डिड यू सिट क्वाइट। अनेन प्रकारेण अत्र एते सर्वे सप्त ककाराः भाषायां प्रयुज्यन्ते। एतेषु आदिस्थाः षट् शब्दाः प्रत्ययानाम् आधारेण सिद्ध्यन्ति। अतः अत्र अन्ते प्रत्येकं शब्दस्य कथं प्रत्ययविधानं भवितुम् अर्हति, किं प्लस त्रल, किं प्लस दा इति अपि स्थापितमस्ति। केवलं सामान्यज्ञानाय एव। अन्तिमः किमर्थम् इति शब्दः किं प्लस अर्थम् इत्यस्य मेलनं कृत्वा इत्यस्य समासं कृत्वा सिद्ध्यति। तत्र अस्याम् आवल्यां कुतः इति शब्दः विद्यते। अयं शब्दः कस्मात् स्थलात् इत्यस्मिन् अर्थे प्रयुज्यते, परन्तु केषुचन स्थलेषु, नो चेत् बहुभिः अपि पण्डितैः केन कारणेन, द लास्ट रो, केन कारणेन अस्मिन् अर्थे अपि कुतः इति शब्दः प्रयुक्तः दृश्यते। यथा कुतः एतावान् विलम्बः, what would we say, किमर्थम् एतावान् विलम्बः, why is so much delay, परन्तु तत्र कुतः एतावान् विलम्बः इति अपि प्रश्नः भवितुमर्हति। भवान् तथा कुतः अकरोत्, किमर्थम् अकरोत्, कुतः आगतोसि, not from where have you come, किमर्थम् आगतोसि, why have you come। अतः कुतः इति शब्दस्य कस्मात् स्थलात्, फ्रॉम वेयर इति अपि अर्थः अस्ति, केन कारणेन इति अपि अर्थः अस्ति। अतः एतादृशाः प्रयोगाः नैव दोषाय, परन्तु प्रारम्भिकस्तरे किमर्थम् इति शब्दः तत्र विद्यते। इत्युक्ते केन कारणेन इत्यस्य कृते किमर्थम् इति शब्दः, इफ यू गो टू द प्रीवियस टेबल, केन कारणेन इत्यस्य कृते किमर्थम् इति शब्दः, कस्मात् स्थलात् इत्यस्य कृते कुतः इति शब्दः। अनेन प्रकारेण भिन्नस्य अर्थस्य कृते भिन्नः शब्दः प्रयुज्यते चेत् प्रारम्भिकस्थले क्लेशाः न भवन्ति। Therefore, for beginners, कुतः इति शब्दः कस्मात् स्थलात्, तथा च किमर्थम् इति शब्दः केन कारणेन इत्यस्मिन् अर्थे एव पाठ्यते, परन्तु तादृशः कुतः इति शब्दस्य केन कारणेन इति अपि प्रयोगः अवश्यं सम्भवति। अनेन प्रकारेण एतेषां शब्दानां वर्णनं कृत्वा अन्ते अस्मिन् पाठे एतत् स्पष्टीकृतमस्ति यत् किं, कुत्र, कदा, कति, कथं, कुतः, किमर्थम् इत्येतान् शब्दान् विहाय अन्येपि बहवः ककारादयः एव प्रश्नवाचकशब्दाः सन्ति। So sapta kakaraha is not a golden rule that there must be only 7 words which start with k, which are question related words and nothing else. अनेके अपि शब्दाः सन्ति, क्व अस्ति, किमुत अस्ति, कियत् अस्ति, किमिव, कीदृक्, किमु, बहवः शब्दाः सन्ति, परन्तु प्रारम्भिकस्थले कति शब्दाः पाठनीयाः, if we teach 100 words people will run away। अतः सामान्यरूपेण मुख्याः सप्त शब्दाः तत्र पाठ्यन्ते। येषाम् एव एकत्र रूपेण सप्त ककाराः इति नाम दीयते। एतत् सर्वम् अस्मिन् पाठे स्पष्टीकृतमस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः द्वितीयः पाठः समाप्तः।
भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः तृतीयः पाठः किमर्थम् इति शब्दस्य विषये अधिकं स्पष्टीकरोति। किमर्थम् इति शब्दः सप्तसु ककारेषु अन्यतमः इति पूर्वम् अस्माभिः दृष्टं। तत्र किमर्थम् इति शब्दः केन कारणेन इत्यस्मिन् अर्थे भवितुम् अर्हति अयं विषयः दृष्टः। इदानीं किञ्चित् अन्यत् पश्यामः। किमर्थम् इति शब्दः केन कारणेन अस्मिन् अर्थे अव्ययरूपेण प्रयुज्यते, विशेषणरूपेण अपि प्रयुज्यते। कः भेदः? अव्ययरूपेण यदा अयं शब्दः प्रयुज्यते तदा तस्य विभक्तिरूपाणि न भवन्ति, केवलं किमर्थम् इत्येव शब्दः दृश्यते। यथा रामायणे किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजम्, why are you crying? Very beautiful way of asking, why are you crying? किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजम्. These kind of phrases, statements, we should try to memorize so that our language automatically becomes more enriched, more beautiful. So किमर्थं प्रतिषिद्धाः स्मः, किमर्थं ब्राह्मणः अयम् उपचर्यते, एतादृशेषु सर्वेषु अपि वाक्येषु किमर्थम् इति शब्दः तत्र अव्ययरूपेण प्रयुक्तः अस्ति. लेट् मी आल्सो क्लारिफै वन थिंग. साहित्यात् स्वीकृतानि यानि कानि उदाहरणानि अत्र मया स्थाप्यन्ते, पुस्तके अपि सन्ति, तेषाम् अर्थलेखनम् अपेक्षितं नास्ति. परन्तु अत्र एतद् वाक्यं स्वीकृत्य अस्मिन् वाक्ये किमर्थम् इति शब्दः केन प्रकारेण प्रयुक्तः अस्ति एतादृशम् अवश्यं प्रष्टुं शक्यते. अनेनैव प्रकारेण विशेषणरूपेण किमर्थम् इति शब्दस्य प्रयोगः. किमर्थः अयं यत्नः, किमर्था सा चर्चा, किमर्थम् इदं चिन्तनम्. So as soon as it becomes विशेषण, त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति. अत्र विशेषणरूपेण प्रयुक्तः किमर्थम् इति शब्दः किं प्लस् अर्थ इत्यस्य समासेन सिद्ध्यति. तत्र त्रिषु अपि लिङ्गेषु रूपाणि भवितुम् अर्हन्ति. अनेन प्रकारेण अत्र अस्मिन् पाठे किमर्थम् इति शब्दस्य अव्ययरूपेण विशेषणरूपेण च केन कारणेन अस्मिन् अर्थे प्रयोगः प्रदर्शितः अस्ति. अन्ते एकः विशेषः नित्यं स्मर्तव्यः. पूर्वमपि मया उक्तं, केन कारणेन इत्यस्मिन् एव अर्थे कुतः इति शब्दः अपि साधुत्वं प्राप्नोति. सप्तानां ककाराणां चर्चा पूर्वं कृता, तस्मिन् समये अयं विषयः मया स्पष्टीकृतः. तत्र कुतः इति शब्दः तु अव्ययरूपेण, तस्य विशेषणरूपेण प्रयोगः नास्ति. कुतः अयं यत्नः, कुतः इयं चर्चा, कुतः इदं चिन्तनं, तत्र अव्ययरूपेण प्रयोगः भवति. किमर्थम् इति शब्दस्य तु अव्ययरूपेण विशेषणरूपेण अपि प्रयोगः सम्भवति. एतत् सर्वम् अस्मिन् पाठे चर्चितमस्ति. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः तृतीयः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः चतुर्थः पाठः किमु, किमुत, किमिति, किमिव, क्व इत्येतेषां प्रश्नवाचकशब्दानां प्रयोगः कथं करणीयः तस्मिन् विषये स्पष्टीकरोति. क्रमेण सर्वेषाम् अपि शब्दानाम् अर्थान् उदाहरणानि च पश्यामः. प्रथमं किमु इति शब्दः. किमु इति शब्दः प्रश्नः, क्वेश्चन. संभावनं, स्टेटिंग अ पॉसिबिलिटी. वितर्कः, एक्सप्रेस अ डाउट. निषेधः, ऑपोजिशन. निंदा, टू डिस्ग्रेस समथिंग. एतेषु सर्वेषु अपि अर्थेषु प्रश्नरूपेण प्रयुज्यते. So asking a question is at the heart, but that question is in the context of stating a possibility or expressing a doubt or doing an opposition and so on. यथा यौवनं धनसम्पत्तिः प्रभुत्वम् अविवेकिता एकैकम् अपि अनर्थाय किमु यत्र चतुष्टयम्. So एकैकम् अपि अनर्थाय, यौवन तारुण्यं,
धन संपत्ति, wealth, prabhutvam, political power, and avivekita, not using your intellect or viveka to do things. Even one of these things can cause havoc. What to talk when there are four? So tatra stating a possibility, expressing a doubt, ityasmin arthe nishedhah api asti. All these things are not good. Ityasmin arthe atra kimu iti shabdah prayuktah drishyate. सूतान यूयं किमुतस्य राज्ञः सुयोधनं वान गुणैः अतीता. किरातार्जुनीय अयं प्रयोगः अस्ति. व्यासः व्यासमहर्षिः पाण्डवान् प्रति इदं वाक्यं ब्रूते. So he asks Pandavas, are you also not the sons of Dhritarashtra? So technically you are in the same family iti arthaha. Sutana yuyam kimutasya rajnyaha. So he is basically expressing a doubt. Are you not his progeny? Are you not his family? Suyodhanam vana gunaihi atita. Have you not surpassed Duryodhana in all the qualities? उभयत्र किमु इति शब्दस्य अन्वयः अस्ति. सूतानयूयं किमुतस्य राज्ञः सुयोधनं वान गुणैः किमु अतीता. अनेन प्रकारेण अत्र किमु इति शब्दः प्रश्नवाचकरूपेण निन्दा. he is probably talking to them as if why are they not performing something properly. एतेषु अर्थेषु प्रयुक्तः अस्ति. अज्ञानसर्पदंष्टस्य ब्रह्मज्ञानौषधं विना किमु वेदैश्च शास्त्रैश्च किमु मन्त्रैः किमौषधैः. सरलः श्लोकः. अत्र पुनरेकवारं निन्दा. If somebody has been bitten by the snake of ignorance, the only solution, the only medicine is the Brahma Jnana. No amount of Vedas, Shastras, Mantras and Aushadhas are going to help. Ajnana Sarpadashtasya Brahma Jnana Aushadham Vina Kimu Vedaischa Shastraischa Kimu Mantraihi Aushadhaihi iti ashayah. अनेन प्रकारेण किमु इति शब्दः प्रश्नरूपेण प्रयुज्यते. किम च उ च इति द्वन्द्वसमासेन नो चेत् कै इति धातोः डिमु इति प्रत्यये कृते अयं शब्दः सिद्ध्यति. द्वितीयः शब्दः किमुत इति. किमुत इति शब्दः सामान्यरूपेण लघुप्रयत्नेन एव कार्यं सिद्ध्यति चेत् अधिकप्रयत्नस्य किं प्रयोजनम्. If a small amount is sufficient, then what to talk about the big amount? No chet adhika prayatnena api karyam na siddhyati. Tarhi laghu prayatnena katham siddhyet. If a big effort is not sufficient, how can you say that a small effort would be sufficient? Etadrushi comparison, etadrusham vikalpam, prashnam, vitarkam, no chet adhikam kim vaktavyam. What to say more? If this much is not sufficient, what to talk about this? Or if this much is sufficient, what to talk about a bigger amount? Asmin arthe prayujyate. Bahuni udaharanani santi. Devadattaha Mahabhashyam adhyapayati. The most complex book on Paninian grammar. Kimuta Laghu Kaumudi, one of the simplest book on Paninian grammar. So if somebody can teach Mahabhashya, what to talk about Laghu Siddhanta Kaumudi? He can definitely teach it. Balaha api etat kartum samarthaha kimuta praudhaha. Sarva vinayanam ekaikam api ayatanam kimuta samavayaha. All the avinayas, even one of them can bring you in trouble. What if you have all of them? ऋषि प्रभावाद मयि नान्तकोपि प्रभुः प्रहर्तुं किमुतान्य हिंस्राः. रघुवंशे नंदिनी धेनुः किं वदति? Because of the blessings of the rishi, antaka sakshat yamarajah, he also cannot do anything to me. Prabhu extremely powerful, he is extremely powerful, still he cannot do anything to me. Why are you saying that I should be afraid of other wild animals? If Yama cannot do anything, what is the story of wild animals? Rishi Prabhavan Mainantakopi Prabhu Prahartum Kimuta Anya Himsraha iti ashayah. Strinam Ashikshita Patutvam Amanushishu Kimutaya Pratibodhavatyaha. Women are skilled in general, and that can be seen even in the animal world. What to talk about learned women of the human race? So Strinam Ashikshita Patutvam Amanushishu Sandrushyate Kimutaya Pratibodhavatyaha. Tvam Apsarasam api spruhaniyo bhavishyasi. Even the Apsaras envy your beauty.
What to talk about human beings? Kimutamanusheenam. Very beautiful prayogas used to express an aspect of adhikam kim vaktavyam. Anena prakarena kimuta iti shabdaha bhashayam prayujyate. Atrapi kim cha uta cha iti dvandva समासः अस्ति. एतादृशः प्रयोगः कैमुतिकन्यायः इति नाम्ना भाषायां प्रसिद्धः अस्ति. So all these are examples of kaimutika nyaya. If something is sufficient, what to talk about big? Or if big thing is not sufficient, what to talk about small? एतादृशः प्रयोगः कैमुतिक न्यायः इति नाम्ना भाषायां प्रसिद्धः अस्ति. अग्रे विद्यमानौ द्वौ शब्दौ किमिति तथा किमिव. वस्तुतः एतौ भिन्नौ शब्दौ न, केवलं तत्र वर्णमेलनं कृतमस्ति. किम प्लस इति इज किमिति, किम प्लस इव इज किमिव. अतः किमिति इति भिन्नः शब्दः नास्ति, परन्तु तादृशं तस्य प्रयोगः दृश्यते. यथा इत्यपि. सो वी से इत्यपि एज इफ इट इज अ सिंगल वर्ड. तत्र इति प्लस अपि इति शब्दद्वयम् अस्ति, परन्तु तादृशः प्रयोगः क्रियते. अनेनैव प्रकारेण किमिति इति शब्दः, किमिव इति शब्दः सामान्य रूपेण किम इत्यस्मिन् अर्थे एव प्रयुज्यते. तत्र अर्थस्य भेदः नास्ति. तर्हि तत्र इति इति शब्दः नो चेत् इव इति शब्दः अधिकरूपेण किमर्थं स्थाप्यते इति चेत् वाक्यालङ्कारार्थं, टु गिव् सम् काइंड ऑफ एम्फसिस्. Not just ask a question, but ask a question with some kind of emphasis, or maybe in a poetic line to ensure that a certain meter, chanda, is fulfilled. Ityetam manasi nidhaya tatra kim ityasya sthane kimiti, no chet kim ityasya sthane kimiva iti shabdaha prayujyate. Kimityapasya bharani yavvane dhrutam tvaya vardhakashobhivalkalam. In the Yavana, why have you removed all your jewelry and has worn a valkala, a simple white cloth, which is typically a characteristic of the old age? Kimityapasya bharanani yavane dhrutam tvaya vardhaka shobhi valkalam. So kimiti iti atra shabdaha prayuktah asti. Kimiva iti shabdasya udaharanam Shakuntale drishyate. Everybody should memorize this shloka. Phenomenal composition by Kalidasa. Sarasijamanu vidham shaivalena api ramyam malinamapi himamshor lakshma lakshmeen tanoti iyam adhika manodnya valkalena api tanvi kimiva hi madhuranam mandanam nakrutinam. Raja Dushyanta sees Shakuntala. She is also in her Yauvana, but she is wearing just a white cloth, white ornament, and he sees her and he says, what a beautiful lady. Anything that she can wear fits on her. Kimivahi madhuranam mandanam nakrutinam. Madhuranam akrutinam. If there is inherent beauty within you, kimiva mandanam na. What external entity does not qualify as an alankara? Iti ashayah. Sarvamapi alankara sadrishameva. Madhuranam akrutinam kimiva mandanam na. When the body itself is beautiful, what could fail to qualify as an ornament? Kimapi na sarvamapi mandanam eva. Iti ashayah. Look at the shloka. He gives some specific examples in the previous line. Sarasija manuvidham shaivalena ramyam. A lotus flower in the mid of a lake is surrounded by all sorts of dirt. Shaivalena. But that dirt itself makes the lotus flower even more beautiful. Malinamapi himamshoho lakshma lakshmim tanoti. The spots on the moon, they actually enhance the beauty of the moon. So, if the actual object is beautiful, anything, let it be dirt, let it be spots, let it be a white vastra, whatever is it, it will only enhance the beauty of that particular object. This is in the first line, he gives two specific examples. In the third line, in the first part, he gives us example of Shakuntala. Iyam adhikamanodnya valkalena tanvi. This Shakuntala becomes even more beautiful. Adhika manodnya valkalena api tanvi. Just one valkala, but she is still appearing extremely beautiful.
So these three are specific instances, and then he qualifies this observation in a very beautiful general sense, which has become an eternal phrase in Sanskrit. Kimiva hi madhuranam mandanam nakrutinam. Just like how a lotus flower gains the beauty because of the panka, just like the himamshu gains the beauty because of the malimyam, just like Shakuntala gains the beauty because of the Valkala, all the inherently beautiful objects, their beauty will increase by whatever thing they are associated with. This is an example of Arthantaranyasa. The first three lines talk about a specific example. The second, the fourth line talks about a general rule. So any shloka which has both these aspects, general and specific, is considered to be the alankara called Arthantaranyasa. अनेन प्रकारेण अत्र किमिव हि मधुराणां मण्डनं नाकृतीनाम् इत्यत्र किमिव इति शब्दः प्रयुक्तः अस्ति. अन्ते क्व इति शब्दः महदन्तरार्थे प्रयुज्यते टू शो एक्स्ट्रीम डिफरेंस. एवरीबडी नोज दिस. क्व सूर्यप्रभवो वंशः क्व चाल्प विषया मतिः तितिर्षूर्दुस्तरं मोहादुडुपेनास्मि सागरम्. क्व वयं क्व परोक्षमन्मथः मृगशावैः सममेधितो जनः. Very beautiful line of Shakuntalam. Raja says, where are we? And where is somebody who is completely oblivious of love? So, where are we? Kva vayam, kva parokshamanmatho mrugashavaihi samamedhito janaha. And the next line over here, parihasa vijalpitam sakhe paramarthena na grihyatam vachaha. I'm just joking, don't take it seriously. So again, very beautiful line in Sanskrit grammar, part of this shloka, which shows the kva as an example. Kva shastra parangataha panditaha kva pamaraha vayam. Where are the scholars and where are we? Anena prakarena mahat antaram yatra vidyate tatra kva iti shabdaha prayuktaha drishyate. क्व इत्येव शब्दः गुणस्य अनुपस्थितिम्, एब्सोल्यूट लैक ऑफ अ क्वालिटी, अस्मिन् अर्थे अपि प्रयुज्यते. एकं वाक्यं दर्शयामि. कादम्बरी इत्यस्मात् ग्रन्थात् उद्धृतं. वेरी ब्यूटिफुल सेंटेंस. क्व ते तद्धैर्यं क्व असौ इन्द्रियजयः. So essentially he is insulting somebody and he says, where is your dhairya, where is your indriya jaya, where is your beauty, where is your calmness, where is your brahmacharya? You don't have anything. Basically he lists qualities and he says, kwate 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 kwate, where do you have this, where do you have this, where do you have this? And he says, don't have anything. So kwate tadhairyam kva asau indriya jayah क्वतद् वशिवत्वं क्वसा प्रशान्तिः क्वतद् ब्रह्मचर्यं क्वसा सर्वविषयनिरुत्सुकता क्वते गुरूपदेशाः क्वतानि श्रुतानि क्वता वैराग्यबुद्धयः क्वतत् उपभोगविद्वेषतत्त्वं क्वता सुखपराङ्मुखता क्व असौ तपस्य अभिनिवेशः क्वसा भोगानामपि रुचिः क्वतत् यौवनानुशासनम्. Very beautiful paragraph from Banas Kadambari. In Veni Samharam, the kva word is used to indicate the meaning of kutra, where. इत्यस्मिन् अर्थे अपि क्व शब्दः प्रयुक्तः दृश्यते. क्व आस्ते दुर्योधनः असौ कथयत. Where is this Duryodhana? Tell me. क्व आस्ते, कुत्र सः उपविशति, शेते इति आशयः. क्व आस्ते दुर्योधनः असौ कथयत. अनेन प्रकारेण अत्र अस्मिन् पाठे क्व इति शब्दः पाठितः अस्ति. तस्य उदाहरणानि दर्शितानि सन्ति. किम इति शब्दात् अत इति प्रत्यये कृते क्व इति शब्दः सिद्ध्यति. एवम् अस्मिन् पाठे किमु, किमुत, किमिति, किमिव तथा क्व इति पञ्च पुनरेकवारं ककारादयः प्रश्नवाचकाः शब्दाः कथं प्रयोक्तव्याः, तेषाम् अर्थः कः, तेषाम् उदाहरणानि कानि इति सर्वं विस्तरेण चर्चितमस्ति. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः चतुर्थः पाठः समाप्तः. भाषापाकः प्रथमः
इत्यस्मिन् पुस्तके विद्यमानौ पञ्चमषष्ठौ पाठौ कति तथा कियत् इत्येतयोः शब्दयोः मध्ये विद्यमानं भेदं सोदाहरणं स्पष्टीकुरुतः। अतः एतयोः पाठयोः अध्याययोः मिलित्वा एव अध्ययनं कुर्मः। तत्र आदौ कति इति शब्दस्य विषये किञ्चित् वदामि। कति इति प्रश्नवाचकः शब्दः संख्यायाः विवक्षायां हाउ मेनी इत्यस्मिन् अर्थे प्रयुज्यते। अयं शब्दः संख्यावाचक शब्दः अस्ति। अस्य त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति, अव्ययं नास्ति, परन्तु त्रिषु अपि लिङ्गेषु समानानि रूपाणि भवन्ति। भवतः गृहे कति जनाः सन्ति? हाउ मेनी पीपल? गंगायाः कति उपनद्यः वर्तन्ते? हाउ मेनी सब्सिडरीज? कति वर्षाणि अतीतानि? हाउ मेनी इयर्स? अतः अत्र पुल्लिङ्गे कति जनाः इति प्रयोगः, स्त्रीलिङ्गे कति उपनद्यः इति प्रयोगः, नपुंसकलिङ्गे कति वर्षाणि इति प्रयोगः। अनेन प्रकारेण यत्र संख्या नंबर इष्यते हाउ मेनी इत्यस्मिन् अर्थे तत्र कति इति शब्दः प्रयुज्यते। अयमेव शब्दः तदा अपि प्रयोक्तुं शक्यते यदा उत्तरं स्पेसिफिकली अंकात्मकं न्यूमेरिक इति नास्ति, परन्तु तत्सम्बन्धिनं पदम् अस्ति। सो बहु मेनी, अनेक नॉट वन, नैक नॉट वन, पंचश 5 or 6, द्वित्र 2 or 3, उपविंश नियरली 20। अतः यत्र गणन साध्यता वर्तते, where the counting is in the picture, तत्र कति इति शब्दस्य प्रयोगः अवश्यं भवितुम् अर्हति। कति जनाः आसन्? बहवः जनाः आसन्। कति लेखन्यः? पञ्चशाः लेखन्यः। कति वर्षाणि अतीतानि? अनेकानि वर्षाणि अतीतानि। अनेन प्रकारेण प्रयोगः अवश्यं साधुत्वं प्राप्नोति। परन्तु कति इति शब्दः हाउ मच इत्यस्मिन् अर्थे न प्रयोक्तव्यः। अंडरस्टैंड द डिफरेंस, हाउ मेनी वर्सेस हाउ मच। हाउ मेनी इत्यस्मिन् अर्थे कति शब्दः भवितुम् अर्हति, हाउ मच इत्यस्मिन् अर्थे अयं शब्दः न प्रयोक्तव्यः। अतः कति मूल्यं, हाउ मच इज द कॉस्ट, एतत् असाधु। कति रूप्यकाणि, हाउ मेनी रुपीज इति साधु। अतः तत्र किञ्चित् चिन्तनं करणीयम्। अत्र प्रश्नः पृच्छते चेत् तत्र न्यूमेरिक आन्सर् भवितुम् अर्हति वा? कति मूल्यम् इत्यत्र उत्तरं कीदृशं भवति? 10 रूप्यकाणि इति उत्तरं भवति। सो द आन्सर इज नॉट अ नंबर, आन्सर इज अ सेंटेंस, 10 and a unit along with it. So that is not acceptable for kati. The answer for kati must be a number and not the extra unit along with it. So kati jalam, how much water? So you will not say 5 water, you will say 5 liters. So that extra thing is not allowed when you say kati. अतः कति जलम इति असाधु, कति लीटर जलम इति उचितम। 5 इति उत्तरम, 5 इति उत्तरम भवितुम् अर्हति। अतः कति लीटर जलम इति उत्तरम। अपि च कति इति शब्दः नित्यं बहुवचने एव प्रयोक्तव्यः। उत्तरम एकवचने अस्ति, द्विवचने अस्ति चेदपि नित्यं बहुवचने एव प्रयोक्तव्यः कति इति शब्दः। यथा कति हस्तौ स्तः इति प्रयोगः अनुचितः अस्ति, हस्तौ इति द्विवचनं न प्रयोक्तव्यम्। ऑब्वियसली द आंसर इज गोइंग टू बी द्वौ हस्तौ, परन्तु प्रश्नः कथं करणीयः? कति हस्ताः सन्ति, कति पादाः सन्ति? द्वौ हस्तौ स्तः, द्वौ पादौ स्तः इति तत्र उत्तरम्। अयं कति इति शब्दः किम् इत्यस्मात् डति इति प्रत्यये कृते सिद्ध्यति। का संख्या परिमाणम् अस्य, what is the number as an answer to this question इति अत्र अर्थः। अतः संख्या इति तत्र विशेषः विषयः मूल्यं जलम् इत्येतेषां संदर्भे कति इति शब्दः न प्रयुज्यते। यथा मया पूर्वम् उक्तं, कति इति शब्दः संख्यावाचकः अस्ति,
अस्य शब्दस्य त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति, समानानि एव भवन्ति, परन्तु विभक्तिरूपाणि भिन्नानि भवितुम् अर्हन्ति। इत्युक्ते प्रथमा विभक्तौ त्रिषु अपि लिङ्गेषु कति इति रूपं, द्वितीया विभक्तौ कति इति रूपं, तृतीया विभक्तिः कतिभिः, कतिभ्यः, कतिभ्यः, कतीनां, कतिषु। तत्र वाक्यानि अपि उदाहरणरूपेण दर्शितानि वर्तन्ते. Let's take one or two examples. Katibhih janaihi pathitam. The book was read by how many people? So kati janaihi pathitam iti na vaktavyam. Don't say kati janaihi pathitam. Kati is not an avyaya. It acts as a visheshana. Janaihi iti shabdah trityayaam asti. अतः कति इति शब्दः अपि तृतीयायाम एव भवेत्. So for example, you will say Sundaraihi janaihi pathitam. Not answer to this question, but in general. You will not say Sundaram janaihi pathitam. Sundara will go in Tritiya because it qualifies janaihi. In the same way, Kati will also go in Tritiya. Katibhihi janaihi pathitam. Similarly, Katinam chhatranam adya upasthitihi. So how many people are there today in our class? 199. Okay. कतीनां छात्राणाम् अत्र उपस्थितिः इति प्रयोगः भवितुम् अर्हति. अनेन प्रकारेण अन्ये अपि प्रयोगाः अत्र निर्दिष्टाः सन्ति. भवन्तः सर्वे अवश्यं पठितुम् अर्हन्ति. तदनन्तरं कियत् इति शब्दस्य विषये पश्यामः. Now this is the counterpart of kati. कति इति शब्दः how many इत्यस्मिन् अर्थे प्रयुज्यते. कियत् इति शब्दः how much इत्यस्मिन् अर्थे प्रयुज्यते. So तत्र संख्यावाचकः शब्दः plus the unit of measurement. The answer involves both of these things together. कियत् इति प्रश्नवाचकः शब्दः परिमाणस्य निर्देशार्थं. किं नाम परिमाणं? Parimana does not only mean unit of measurement. Parimana is anything that indicates an amount which involves a number and the unit of measurement. एतादृशं कियत् इति शब्दः प्रयुज्यते. भारनिर्देशार्थं कियान् भारः अस्य. सो कियत् इति शब्दः अपि विशेषणरूपेण प्रयुज्यते. त्रिषु अपि लिङ्गेषु तस्य रूपाणि भवन्ति. अतः पुल्लिङ्गे भारः अस्ति. अतः कियान् भारः अस्य. How much is the weight? Now we'll not say just 5. We'll say 5 kgs. So pancha prasthaha. Prasthaha iti tasmin kale prasiddham ekam parimanam, unit of measurement. Dirghata nirdeshartham. Kiyati dirgha iyam rajjuhu. How long is the rope? Sapta angulyaha iti dirgha. Aunatya nirdeshartham, to indicate the height. So understand various ways to indicate the weight, to indicate the length or width, whatever, to indicate the height. Kiyan unnataha ayam vrikshaha, dashapadaha, 10 feet tall. Duratva nirdeshartham, to indicate the distance. Kiyati dure tava gruham. So dure iti saptami asti. Kiyati iti saptami vibhaktau prayujyate. Kiyati dure tava gruham, dasha yojanani, 10 yojanas iti uttaram. अनेन प्रकारेण कियत् इति शब्दः किं परिमाणम् अस्य, टू इंडिकेट एन अमाउंट, अस्मिन् अर्थे प्रयुज्यते. किम् इत्यस्मात् शब्दात् वतुप् इति प्रत्यये कृते कियत् इति शब्दः सिद्ध्यति. अयं शब्दः मूल्यम् इत्यस्य निर्देशार्थं, नो चेत् समयः इत्यस्य निर्देशार्थम् अपि प्रयोक्तुं शक्यते. यथा कियत् मूल्यं, हाउ मच इज द कॉस्ट. कियान् समयः, व्हाट्स द टाइम. अनेन प्रकारेण अपि अस्य शब्दस्य प्रयोगः दृश्यते. परन्तु सामान्य रूपेण तत्र कियत् इत्यस्य स्थाने किम् इति शब्दः प्राधान्येन प्रयोक्तव्यः. So if you see the trend of the scholars for asking the mulya, the cost, the typical prayogas that you see in the sahitya are kim mulyam instead of kiyat mulyam. Similarly, samayah ityasya krute kaha samayah instead of kiyan samayah. अतः मूल्यं तथा समयः इत्यस्य कृते कियत् इति शब्दः अनुचितः नास्ति, परन्तु तत्र recommendation किम्. So some things are outrightly wrong. This is not one of them.
But then what is the scholarly recommendation? The recommendation. So that's what we call shishta prayoga. Shishta prayoga is scholarly usage, scholarly recommendation. What is the recommendation? कः इति शब्दस्य किम् इति शब्दस्य तत्र प्रयोगः भवेत् किं मूल्यं 100 रूप्यकाणि कः समयः दशवादनम् अनेन प्रकारेण कियत् इति शब्दः समासे अपि भवितुम् अर्हति कियान् प्लस भारः इत्यत्र समस्तपदं कृत्वा कियद् भारः इति भवितुम् अर्हति कियत् दीर्घा इयं रज्जुः कियद् धनं प्राप्तम् सो व्यस्त व्यस्त इज सेपरेट प्रयोग कैन बी कियती दीर्घा कियान् भारः परन्तु समस्तपद निर्माणे कियत् इति प्रातिपदिकमेव तत्र प्रयुज्यते कियद् भारः कियद् दीर्घा कियद् धनम् अनेन प्रकारेण कियत् इति शब्दः क्रियाविशेषण रूपेण an adjective of the verb क्रियाविशेषण रूपेण अपि प्रयुज्यते क्रियाविशेषण रूपेण प्रयुज्यमानाः शब्दाः नित्यं नपुंसकलिङ्गे भवति द्वितीया विभक्तौ भवन्ति एकवचने भवन्ति सो क्रियाविशेषण रूपेण कियत् इति शब्दः कियत् इत्यस्मिन् एव रूपे सो नपुंसकलिङ्ग द्वितीया एकवचनम् ऑफ कियत् इज कियत् सो कियत् इत्यस्मिन् रूपे एव प्रयुज्यते सः कियत् खादति हाउ मच इज ही ईटिंग सः कियत् जानाति हाउ मच डज ही नो तत् कियत् डयते हाउ हाई डज इट फ्लाई अनेन प्रकारेण कियत् इति शब्दः अत्र सर्वत्र प्रश्नः कस्मिन् सन्दर्भे अस्ति खादन क्रियायाः विशिष्टः प्रश्नः ज्ञान क्रिया विशिष्टः प्रश्नः डयन क्रिया विशिष्टः प्रश्नः अनेन प्रकारेण क्रियायाः निर्देशार्थं क्रियायाः विषये अधिकं ज्ञातुम् अपि कियत् इति शब्दः भवितुम् अर्हति इदानीं कश्चन विशेषः विषयः कियत् इति शब्दः यथा मया उक्तम् एकवचने द्विवचने बहुवचने अपि प्रयुज्यते द्विवचने सामान्यरूपेण प्रयोगाः न्यूनाः सन्ति तादृशाः न दृश्यन्ते अतः पूर्वं सर्वत्र एकवचने एव मया प्रयोगाः दर्शिताः कियान् कियति कियति सर्वत्र एकवचने प्रयोगाः सन्ति कियत् इति शब्दः बहुवचने यदा प्रयुज्यते तदा तत्र हाउ मेनी इति अर्थः अपि भवितुम् अर्हति सो हाउ मेनी इत्यस्मिन् अर्थे कति इति शब्दः अस्ति परन्तु कियत् इति शब्दः बहुवचने नॉट एकवचनं कियत् इति शब्दः बहुवचने यदा प्रयुज्यते तदा हाउ मेनी इत्यस्मिन् अर्थे अपि प्रयोक्तुं शक्यते हाउ मच इति तु अस्ति एव सो दैट इज नॉट बीइंग रिमूव्ड इन एडिशन टू दैट हाउ मेनी इत्यस्मिन् अर्थे अपि भवितुम् अर्हति सो कति वृक्षाः आसन् हाउ मेनी ट्रीज वेर देयर और कियन्तः वृक्षाः आसन् कियन्तः इन दिस कॉन्टेक्स्ट इट डज नॉट मीन हाउ मच तत्र हाउ मेनी इति अर्थः अस्ति कति नद्यः दृष्टाः नो चेत् कियत्यः नद्यः दृष्टाः प्रथमा बहुवचने कति शब्दस्य सर्वत्र कति इत्येव रूपं भवति परन्तु कियत् इति शब्दस्य प्रथमा बहुवचने पुल्लिङ्गे कियन्तः इति रूपं स्त्रीलिङ्गे कियत्यः इति रूपं नपुंसकलिङ्गे कियन्ति इति रूपं कियन्ति फलानि पतितानि हाउ मेनी फ्रूट्स हैव फॉलन डाउन अनेन प्रकारेण अत्र कः आशयः कियत् इति शब्दः बहुवचने कति शब्दसदृशः भवितुम् अर्हति परन्तु कति इति शब्दः कियत् शब्दसदृशः न प्रयोक्तुं शक्यते सो कियत् कैन बी यूज्ड इन हाउ मच दैट इज द मेन मीनिंग परन्तु बहुवचने हाउ मेनी इत्यपि भवति कति इति शब्दस्य केवलं हाउ मेनी इति भवति तत्र हाउ मच इति न भवति इति अत्र आशयः स्पष्टीकृतः अस्ति अत्र अग्रिमपत्रे कियत् इति शब्दस्य सर्वासु अपि विभक्तिषु त्रिषु अपि लिङ्गेषु रूपाणि प्रदर्शितानि सन्ति some of you might have already memorized this table those of you who have not please make sure to memorize these tables very useful in the long run so कियान् कियन्तौ कियन्तः इति पुल्लिङ्गे भवति कियति कियत्यौ कियत्यः नदी शब्दसदृशानि रूपाणि स्त्रीलिङ्गे भवन्ति कियत् कियति कियन्ति कियत् कियति कियन्ति इति रूपाणि नपुंसकलिङ्गे भवन्ति एतेषां सर्वेषाम् अत्र वाक्ये अपि मया प्रयोगः दर्शितः अस्ति कियान् भारः अस्य पुल्लिङ्गे प्रयोगः कियती दीर्घा इयं रज्जुः स्त्रीलिङ्गे प्रयोगः
कियत् गहनं वनं नपुंसकलिङ्गे प्रयोगः। अनेन प्रकारेण सर्वासामपि विभक्तीनाम् अपि अत्र उदाहरणं दर्शितमस्ति। लेट्स् टेक् one for example. कियतः दूरात् आनेयम्, from how much distance should I bring it? So दूर इत्यत्र how much, 5 किलोमीटर 10 किलोमीटर इति उत्तरम् अपेक्षते। अतः अत्र कियत् इति शब्दः तस्यापि पंचमी एकवचनं कियतः दूरात् आनयम्। नो चेत् कियताबलेन इदं कार्यं कृतम्। अनेन प्रकारेण अत्र कियत् इति शब्दस्य भिन्नासु विभक्तिषु प्रयोगः दर्शितः अस्ति। अनेन प्रकारेण अत्र पंचमे पाठे तथा षष्ठे पाठे मिलित्वा कियत् इति शब्दः तथा च कति इति शब्दः इत्येतयोः शब्दयोः अर्थौ प्रयोगाः कथं भवन्ति, रूपाणि कथं भवन्ति, वाक्येषु प्रयोगः कथं भवितुम् अर्हति, एतत् सर्वं विस्तरेण प्रतिपादितम् अस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः पञ्चमः तथैव च षष्ठः पाठः समाप्तः। किञ्च अत्रैव अस्माकम् आवल्यां विद्यमानं द्वितीयं प्रकरणं प्रश्नवाचकशब्दाः इति अपि समाप्तम्।